ॐ नमो भगवते वासुदेवाय। ब्रह्मोवाच नौमीड्यते भ्रवपुषे तडिदम्बराय गुञ्जावतं सपरिपिच्छलसन्मुखाय वन्यस्रजे कवलवेत्रविषाणवेणुलक्ष्मश्रिये मृदुपदे पशुपाङ्गजाय अस्यापि देववपुषो मदनुग्रहस्य स्वेच्छामयस्य न तु भूतमयस्य कोऽपि नेशे महित्ववसितुं मनसान्तरेण साक्षात्तवैव किमुतात्मसुखानुभूतेः ज्ञाने प्रयासमुदपास्य नमन्तयेव जीवन्ति सन्मुखरितां भवदीयवार्तां स्थाने स्थिता श्रुतिगतां तनुवाङ्मनोभिः ये प्रायशोजितजितोऽप्यसितैस्त्रिलोक्याम् श्रेयश्रुतिं भक्तिमुदस्य ते विभो क्लिश्यन्ति ये केवलबोधलब्धये तेषामसौ क्लेशलयेव शिष्यते नान्यद्यथा स्थूलतुषावघातिनां पुरेह भूमन् बहवोऽपि योगिनः त्वदर्पितेह निजकर्मलब्धया विबुध्यभक्त्यैव कथोपनीतया प्रपेदिरेञ्जोच्युतते गतिं परां तथापि भूमन्महिमा गुणस्य ते विबोद्धुमर्हत्यमलान्तरात्मभिः अविक्रियात् स्वानुभवादरूपतः ह्यनन्यबोध्यात्मतया न चान्यथा गुणात्मनस्तेऽपि गुणान् विमातुं हितावतीर्णस्य क ईशिरेस्य कालेन जैर्वा विमिताः सुकल्पैः भूपांसवक्षेमिहिकाद्युभासः तत्तेऽनुकम्पां सुसमीक्षमाणः भुञ्जानयेवात्मकृतं विपाकं हृद्वाग्वपुर्भिर्विदधन्नमस्ते जीवेत यो मुक्तिपदे सदाय भाग पश्येशमेनार्यमनन्त आद्ये परात्मनि त्वय्यपि मायि मायिनि मायां वितत्येक्षितुमात्मवैभवं ह्यहं कियानैच्छमिवार्चिरग्नौ अतः क्षमस्वाच्युतमे रजो भुवो ह्यजानतस्त्वत्पृथगीशमानिनः अजावलेपान्धतमोऽन्धचक्षुषजेषोऽनुकम्प्यो मयि नाथवानिधि क्वाहन्तमो महदहङ्खचराग्निवार्भूसंवेष्टिताण्डघटसप्तवितस्तिकायः क्वे दृग्विधा विगणिताण्डपराणुचर्यावाताध्वरोमविवरस्य च ते महित्वम् उत्क्षेपणं गर्भगतस्य पादयोः किं कल्पते मातुरधोक्षजागसे किमस्ति नास्ति व्यपदेशभूषितं तवास्ति कुक्षे कियदप्यनन्तः जगत्त्रयान्तोदधि सम्प्लबोधे नारायणस्योदरनाभिनालात् विनिर्गतोऽजस्त्विति वाङ्न वै मृषा किन्त्वीश्वरत्वन्न विनिर्गतोऽस्मि नारायणस्त्वं न हि सर्वदेहिनाम् आत्मास्यधीशाखिललोकसाक्षी नारायणोऽङ्गं नरभूजलायनात्तच्चापि सत्यं न तवैव माया तच्चेज्जलस्थं तव सज्जगद्वपुः किं मे न दृष्टं भगवंस्तदैव किं वा सुदृष्टं हृदि मे तदैव किन्नो सपद्येव पुनर्व्यदर्शि अत्रैव मायाधमनावतारे ह्यस्य प्रपञ्चस्य बहिस्फुटस्य कृत्स्नस्य च अन्तर्जठरे जनन्या मायात्वमेव प्रकटीकृतन्ते यस्य कुक्षाविदं सर्वं सात्मं भाति यथा तथा तत्त्वय्यपीह तत्सर्वं किमिदं मायया विना अद्यैव त्वदृतेस्य किं मम न ते मायात्वमादर्शितम् एकोऽसि प्रथमं ततो व्रजसुहृद्वत्साः समस्ता अपि तावन्तोऽसि चतुर्भुजास्तदखिलैः साकं मयोपासिताः
तावन्त्येव जगन्त्यभूस्तदमितं ब्रह्माद्वयं शिष्यते अजानतान् त्वत्पदवीमनात्मन्यात्मात्मना भासि वितत्य माया सृष्टा विवाहं जगतो विधान इव त्वमेषोऽन्त इव त्रिनेत्रः सुरेष्वृषिष्वीश तथैव नृष्वपि तिर्यक्षुयादस्वपि ते जनस्य जन्मासतां दुर्मदनिग्रहाय प्रभो विधातः सदनुग्रहाय च को वेत्ति भूमन् भगवन् परात्मन् योगेश्वरोऽतीर्भवतस्त्रिलोक्याम् क्व वा कथं वा कति वा कदेति विस्तारयन् क्रीडसि योगमायाम् तस्मादिदं जगदशेषमसत्स्वरूपं स्वप्नाभमस्तधिषणं पुरुदुःखदुःखम् त्वय्येव नित्यसुखबोधतनावनन्ते मायातबुद्ध्यदपि यत्सदिवावभाति एकस्त्वमात्मा पुरुषः पुराणः सत्यस्वयं ज्योतिरनन्त आद्यः नित्योऽक्षरोऽजस्रसुखो निरञ्जनः पूर्णोऽद्वयो मुक्त उपाधितो मृतः एवं विधन् त्वां सकलात्मनामपि स्वात्मानमात्मात्मतया विचक्षते गुरुवर्कलब्धोपनिषत्सु चक्षुषा एते तरन्तीव भवानृतां बुद्धिम् आत्मानमेवात्मतया विजानतां तेनैव जातं निखिलं प्रपञ्चितम् ज्ञानेन भूयोऽपि च तत्प्रलीयते रज्ज्वामहेर्भोगभवाभवो यथा अज्ञानसंज्ञौ भवबन्धमोक्षौ द्वौ नाम नान्यौ स्तरतज्ञभावात् अजस्रचित्यात्मनि केवले परे विचार्यमाणे तरणाविवाहनी त्वामात्मानं परं मत्वा परमात्मानमेव च आत्मा पुनर्बहिर्मृग्य अहोज्ञजनदाज्ञता अन्तर्भवेनन्दभवन्तमेव ह्यतत्यजन्तो मृगयन्ति सन्तः असन्तमप्यन्त्य हि मन्तरेण सन्तं गुणन्तं किमुयन्ति सन्तः अथापि ते देवपदाम्बुजद्वयप्रसादलेशानुगृहीत एव हि जानाति तत्त्वं भगवन्महिम्नो न चान्यये कोऽपि चिरं विचिन्वन् तदस्तु मे नाथ स भूरिभागो भवेत्र वान्यत्र तु वा तिरश्च येनाहमेकोऽपि भवज्जनानां भूत्वा निषेवे तव पादपल्लवम् अहोतिधन्या व्रजगोरमण्यस्तन्यामृतं पीतमतीव ते मुदा यासां विभो वत्सरात्मजात्मना यत्तृप्तयेद्यापि न चालमध्वराः अहो भाग्यं नन्दगोपौरजौकसां यन्मित्रं परमानन्दं पूर्णं ब्रह्म सनातनम् येषान्तु भाग्यमहिमाच्युततावदास्ताम् एकादशैव हि वयं बत भूरिभागाः एतद्धृषीकचषकैरसकृत्पिबामः शर्वादयोऽङ्घ्युदजमध्वमृता सवन्ते तद्भूरिभाग्यमिह जन्म किमप्यटौ याम् यद्गोकुलेऽपि कतमाङ्घ्रिरजोऽभिषेकम् यज्जीवितं तु निखिलं भगवान् मुकुन्दस्त्वद्यापि यत्पदरजश्रुतिमृग्यमेव येषां घोषनिवासिनामुत भवान् किन्देवरातेति नश्चेतो विश्वफलात् फलं त्वदपरं कुत्राप्यजन्मुह्यति सद्वेषादिव पूतनापि सकुलात् त्वामेव देवापिता यद्धामार्थसुहृत्प्रियात्मतनयप्राणाशयास्त्वत्कृते तावद्रागादजस्तेनास्तावत्कारागृहं गृहं तावन्मोहोऽङ्घ्रिनिगडो यावत्कृष्णनते जनाः प्रपञ्चं निष्प्रपञ्चोऽपि विडम्बयसि भूतले प्रपन्नजनतानन्दसन्दोहं प्रथितं प्रभो जानन्त एव जानन्तु किं बहूक्त्या न मे प्रभो मनसो वपुषो वाचो वैभवन्तव गोचरः अनुजानीहि मां कृष्ण सर्वं त्वं वेत्सि सर्वदृक् त्वमेव जगतां नाथो जगदेतत्तवार्पितम्
श्रीकृष्णवृष्णिकुलपुष्करजोषदायिन् क्ष्मानिर्जरद्विजपशोदधिवृद्धिकारिन् उद्धर्मशार्वरहरक्षितिराक्षसधृगाकल्पमार्कमर्हन् भगवन् नमस्ते। श्रीशुक उवाच इत्यभिष्टूय भूमानन्त्रिः परिक्रम्य पादयोः नत्वाभीष्टं जगद्धाता स्वधाम प्रत्यपद्यत। ततोऽनुज्ञाप्य भगवान् स्वभुवं प्रागवस्थितान् वत्सान् पुलिनमानिन्ये यथा पूर्वसखं स्वकम् एकस्मिन्नपि यातेऽब्दे प्राणे सञ्चान्तरात्मनः कृष्णमायाहता राजन् क्षणार्धं मे निरेर्भकाः किङ्किन्न विस्मरन्तीह मायामोहितचेतसः यन्मोहितं जगत्सर्वमभीक्ष्णं विस्मृतात्मकम् ऊचुश्च सुहृदः कृष्णं स्वागतं तेति रंहसा नैकोऽप्यभोजिकबलये तस्साधु भुज्यताम्। ततो हसन् हृषीकेशोऽभ्यवहृत्य सहार्भकैः दर्शयंश्चर्माजगरं न्यवर्तत वनाद्व्रजम्। बर्हप्रसूननवधातु विचित्रिताङ्गः प्रोद्दामवेणुदलशृङ्गरवोत्सवाढ्यः वत्सान् गृणन्ननुगगीतपवित्रकीर्तिर्गोपीदृगुत्सवदृशिः प्रविवेशगोष्ठम्। अद्यानेन महाव्यालो यशोदानन्दसूनुना हतोऽविता वयञ्चास्मादिति बाला व्रजे जगुः। राजोवाच ब्रह्मन् परोद्भवे कृष्णे इयान् प्रेमा कथं भवेत् यो भूतपूर्वस्तोकेषु स्वोद्भवेष्वपि कथ्यताम्। श्रीशुक उवाच सर्वेषामपि भूतानां नृपस्वात्मैव वल्लभः इतरे पत्यवित्ताद्यास्तद्वल्लभतयैव हि तद्राजेन्द्र यथा स्नेहः स्वस्वकात्मनि देहिनां न तथा ममतालम्ब्यपुत्रवित्तगृहादिषु देहात्मवादिनां पुंसामपि राजन्यसत्तमा यथा देहः प्रियतमस्तथा न ह्यनुये च तम्। देहोऽपि ममता भाक्चेत्तर्ह्यसौ नात्मवत्प्रियः यज्जीर्यत्यपि देहेऽस्मिन् जीविताशा बलीयसी। तस्मात् प्रियतमस्वात्मा सर्वेषामपि देहिनां तदर्थमेव सकलं जगदेतच्चराचरम्। कृष्णमेनमवेहि त्वमात्मानमखिलात्मनां जगद्धितायसोऽप्यत्र देही वा भाति मायया। वस्तुतो जानतामत्र कृष्णं स्थास्नु च रिष्णु च भगवद्रूपमखिलं नान्यद्वस्त्विह किञ्चन। सर्वेषामपि वस्तूनां भावार्थो भवति स्थितः तस्यापि भगवान् कृष्णः किमतद्वस्तुरोप्यताम्। समाश्रिताये पदपल्लवप्लवं महत्पदं पुण्ययशो मुरारेः भवाम्बुधिर्वत्सपदं परं पदं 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 यद्विपदान्न तेषाम्। एतत्ते सर्वमाख्यातं यत्पृष्टोऽहमिह त्वया यत्कौमारे हरिकृतं पौगण्डे परिकीर्तितम्। एतत्सुहृद्भिश्चरितं मुरारे रघार्दनं शाद्वलजेमनं च व्यक्तेतरद्रूपमजोर्वभिष्टवं शृण्वन् गृणन्नेति नरोऽखिलार्थान्। एवं विहारैः कौमारैः कौमारं जहतुर्व्रजे नीलायनैः सेतुबन्धैर्मर्कटोत्प्लवनादिभिः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे ब्रह्मस्तुतिर्नाम चतुर्दशोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।